जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयाः तेजो वारिमृदां यथा विनिमये यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवो विनेदुस् तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलं यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपतितीर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां तं व्याससूनुमुपयामि गुरुं मुनीनाम् येषाम् आपादमौलि पर्यन्त स्मरण मात्रेण सर्वाण्यपि दुरितानि प्रणश्यन्ति ये सर्वे अर्थाश्च सिद्ध्यन्ति येषां वाचम् अर्थोऽनुधावति तादृशानां दिव्यचरितानां स्वामी भजनानंद महाराज पादानां चरण नलिनयोः मम साष्टांगं प्रणामं विनिवेद्य उपस्थितेभ्यः अस्माकं विश्वविद्यालयस्य न केवलम् अस्माकं विश्वविद्यालयस्यैव अपितु सम्पूर्ण संस्कृतकुटुम्बस्य गौरवभूतेभ्यः वेदांगादिशास्त्रसंरक्षकेभ्यः यतिचक्रचूडामणिभ्यः पूज्यपादेभ्यः स्वामी आत्मप्रियानंद महाराजेभ्यः मम साष्टांगं प्रणामं समर्प्य उपस्थितेभ्यः अन्येभ्यः महाराजपादेभ्यः ब्रह्मचारी महाराजपादेभ्यश्च मम प्रणतिततीः समर्प्य विभागाध्यक्ष महोदयाम् आरभ्य सर्वेभ्यः आचार्येभ्यश्च मम प्रणामाः अभ्यागतेभ्यः नागरिकेभ्यः अपि प्रणामं विनिवेद्य छात्रेभ्यः छात्राभ्यश्च शुभाशयान् वितत्य अहं भगवतः दत्तात्रेयस्य चतुर्विंशतिः गुरून् परिचाययामि। तत्र यदा भगवान् कृष्णः धराधाम त्यक्त्वा गोलोकं प्रति गन्तुं चिकीर्षु आसीत् तदा सः उद्धवं प्रति अवोचत्, हे उद्धव, मया यदर्थम् अवतारः अहम् अवततार तद् मया सर्वोऽपि कृतः अस्ति, अतः इतः परम् अहं स्वधाम गच्छामि इत्येव सर्वेषां देवानां ब्रह्मणः इन्द्रादिदेवानाम् इच्छा वर्तते। अतः इतः परम् अत्र अचिरात् कलिकालस्य प्रभावो भविष्यति। अतः भवान् अपि स्वगृहबन्धुषु स्नेहं परित्यज्य सर्वत्र भारतभूमौ भ्रमणं करोतु, सन्यासधर्मं स्वीकरोतु इत्यर्थः। तत्र भगवान् वदति, मया निष्पादितं यत्र देवकार्यम् अशेषतः यदर्थम् अवतीर्णोऽहम् अंशेन ब्रह्मणार्थितः, अपि च मम कुलमपि इतः परं नङ्क्ष्यति इत्यपि भगवान् अवोचत्। मम कुलं वे शापनिर्दग्धं नङ्क्षत्यन्योन्य विग्रहात् समुद्रः सप्तमेन्येतां पुरीं च प्लावयिष्यति। यर्ह्येव अयं मया त्यक्तो लोकोऽयं नष्टमङ्गलः भविष्यति अचिरात् साधो कलिनापि निराकृतः। यथा यस्मिन् क्षणे अहम् एतद्धराधाम त्यक्ष्यामि
तस्मिन् क्षणे एव अत्र ये मङ्गलविशेषाः भवन्ति ते सर्वेपि नष्टाः भविष्यन्ति। न वास्तव्यं त्वयेवेह मया त्यक्ते महीतले जनो अधर्म रुचिर्भद्र भविष्यति कलो युगे। त्वं तु सर्वं परित्यज्य स्नेहं स्वजन बंधुषु मय्यावेश मनः सम्यक् समदृक् विचरस्वगाम। अतः भवान् सर्वं त्यक्त्वा भारत भूमौ विचरणं करोतु, एकत्र एकस्मिन् स्थाने न तिष्ठतु इति तेषाम् आशयः। यो तदा उद्धवः वदति योगेश योग विन्यास योगात्मन योग संभवः निःश्रेयसाय मे प्रोक्तः त्यागः संन्यास लक्षणः। त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन अभक्तेरिति मे मतिः। तदा उद्धवः वदति हे भगवान, ये तु भक्ताः सन्ति ते तु कथंचित् विषयाणां त्यागः कर्तुं शक्यते, किन्तु त्वयि अभक्तानां विषयाणां कथंचिदपि त्यागो न भवति। अतः कथं तत् त्यक्तव्यं, संन्यास धर्मः कः अस्ति, मानवैः कथम् अत्र वस्तव्यम् इति विषयम् अधिकृत्य माम् उपदिशतु इति। तदा भगवान् कृष्णः एकं दृष्टान्तेन तं बोधयति। स च दृष्टान्तः अवधूतोपाख्यान इति नाम्नः प्रसिद्धः वर्तते। तत्र यदु कश्चन राजा आसीत् नाम चंद्रवंशे, तेन सह अवधूतस्य संवादं भगवान् कृष्णः तस्य निकटे प्रस्तौति। अवधूतं द्विजं कञ्चित् चरन्तम् अकुतो भयं कविं निरीक्ष्य तरुणं यदु प्रपृच्छ धर्मवत्। कुतो बुद्धि इयं ब्रह्मन् अकर्तु सुविशारदः यामासाद्य भवान् लोके विद्वान् शरति बालवत्। जनेषु दह्यमानेषु कामलोभादवाग्निना न तप्यते अग्निना मुक्तो गंगाम्बस्थ इव द्विपा। यदु राजा तम दत्तात्रेयं पृच्छति, भगवन्तं अवधूतं पृच्छति, सर्वेपि जनाः कामलोभादि दावाग्निना भस्मीभूताः जायमानाः सन्ति, नश्यमानाः सन्ति, किन्तु भवान् तु कथंचिदपि तस्य प्रभावो भवति न भवति। यथा संपूर्ण अरण्ये यदा दावानलः भवति तदा सर्वेपि प्राणिनः नष्टाः भवन्ति, किन्तु हस्ति गजः गंगायां प्रविशति। अतः गंगायां प्रवेशेन तस्य दावाग्नेः प्रभावो यथा न भवति, तद्वत् भवान् अत्र संसारे लोभ मोह मायादिभिः विरक्तः वर्तते, तस्य प्रभावो भवति नास्त्येव, तत्कारणं किम् इति पृच्छति। तदा अवधूतः भगवान् दत्तात्रेयः तं वदति मया 24 गुरवः आश्रिताः सन्ति, तेभ्यो मया काचित् शिक्षा प्राप्ता अस्ति, यथा तेभ्यः मया शिक्षा प्राप्ता तथा अहं भवते वदामि। सन्ति मे गुरवो राजन् बहवो बुद्ध्युपाश्रिताः यतो बुद्धिम् उपादाय मुक्तोटामीह तान् शृणु। पृथिवी वायु आकाशम् आपो अग्नि चंद्रमा रविः कपोतो अजगरः सिंधु पतंगो मधुकृत गजः मधुहा हरिणो मीनः पिंगला कुरोरोर्भकः कुमारी शरकृत सर्पः ऊर्णनाभि सुपेशकृत। इमे अस्य 24 गुरवाः। पृथिवी वायुः आकाशः आपः नाम जलम, अग्नि चंद्रमा रवि सूर्य कपोतः अजगरः सिंधु समुद्रः पतंगः कीट विशेषः मधुकृत भ्रमरः मधुमक्षिका इति गजः एवं मधुहा मधुम हरति मधुम हन्ति इति मधुहा यः मधु स्वीकरोति मधुहा हरिणः मीनः पिंगला काचित् वैश्या आसीत् पिंगला कुररोर्भकः कुररः पक्षी विशेषः अर्भकः बालः कुमारी शरकृत नाम यः शरं करोति
तक्षकः, सर्पः ऊर्णनाभि, ऊर्णनाभि नाम स्पाइडर इति, सुपेशकृत् कीट विशेषः एव। एते मे गुरवो राजन् चतुर्विंशत्याश्रिताः शिक्षावृत्तिभिः एतेषाम् अन्वशिक्षं यहात्मनः। यतो यदनुशिक्षामि यथा वा नहुसात्मजा तत्तथा पुरुष व्याघ्र निबोध कथयामि ते, कस्मात् गुरोः मया किं शिक्षितम् इति इदानीं वदति। पृथिवीता तेन वदति धैर्यं शिक्षितं। पृथिव्याम् अस्माभिः गर्तः क्रियते, यत्किमपि वा क्रियते, तस्य पूजा वा क्रियते, सा तथैव धैर्येण तिष्ठति। अतः पृथिवी इति गुरो सकाशात् तेन धैर्यं प्राप्तं। धैर्यं कथम् अस्माभिः आश्रयणीयम् इति प्राप्तं। भूतैः आक्रम्यमाणेऽपि धीरो देववशानुगैः तद्विद्वान् न चलेत् मार्गात् अन्वशिक्षं शिते व्रतम्। यथा तत्र रामायणेऽपि भगवता श्रीरामस्य विशेषणत्वेन किं तत् उक्तं, समुद्र इव गाम्भीर्ये धैर्येण हिमवान् इव विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः, कालाग्निसदृशे क्रोधे क्षमया पृथिवी समा। अतः यथा पृथिवी क्षमायुक्ता भवति तद्वदेव भगवान् तद्वदेव मनुष्यैः क्षमायुक्तैः भाव्यं। किंचित प्रतिकूल अवस्था भवति चेत् तत्र कोपो वा दुःखं वा न कर्तव्यम्। एवमेव वायुः द्वितीयं गुरु वायुः असंगता। वायुः सर्वत्र संचरति। यस्मिन् प्रदेशे दुर्गन्धः भवति तत्र सा शीघ्रं न गच्छति, यत्र च सुगन्धः भवति तत्रापि न तिष्ठति। अतः समान रूपेण वहति। एवमेव वायो गन्धः न भवति, पृथ्वीनिष्ठ गन्धः तस्मिन् भासते, किन्तु यद् दुर्गन्धः भवति तत् शीघ्रं न त्यजति, यत् सुगन्धः भवति तद् स्वीकृत्य न स्थापयति। अतः असंगतता तेन तथा शिक्षितं। विषयेष्वाविशन् योगी नाना धर्मेषु सर्वतः गुणदोष व्यपेयात्मा न विसज्जेत वायुवत्। तदनन्तरं पृथ्वी वायु आकाशः। आकाशात् व्यापकत्व अनुभूति तेन प्राप्ता। यथा आकाशः सर्वत्र भवति, यद्यपि घटाकाश मठाकाश इत्यादि उपाधि भेदेन आकाशे भेदः कल्प्यते, तथापि आकाशः निरवच्छिन्नः एक एव भवति। तद्वत् आत्मा जीव जन्तु कीट वनस्पति इत्यादि रूपेण उपाधि भेदेन भिद्यते चेदपि सर्वत्र एका एव आत्मा अस्ति। अतः सर्वव्यापकता तेन तस्मात् ज्ञातम्। अंतर्हितस्य स्थिरजंगमेषु ब्रह्मात्म भावेन समन्वयेन व्याप्त्या व्यवच्छेद असंगमात्मनो मुनिर्नभस्त्वं विततस्य भावयेत्। एवमेव अपरः गुरु भवति आपः। जलं संगदोषेण संसर्गदोषेण दूषितं भवति चेदपि वस्तुतः तस्य स्वभावः मधुरः स्वच्छ एव भवति। अतः मनुष्यस्य सामान्य स्वभावः शुद्ध एव अस्ति। संसर्गेण दोषयुक्तो भवति चेदपि वस्तुतः सा दोषी न भवति, अथवा सा दुष्टः एव इति न। अतः जलस्य प्रकृति यथा शुद्धा वर्तते तथैव मनुष्यस्यापि प्रकृति शुद्धा एव भवति। स्वच्छा प्रकृतितः स्निग्धो माधुर्य तीर्थ भूनृणां मुनि पुनात्यपां मित्रं इक्षोस्पर्श कीर्तनैः। अपरः गुरु भवति अग्नि। अग्नि सर्वं भक्षयितुम् अर्हति, सर्वं स्वीकर्तुम् अर्हति, तथापि तस्य न वा उदरम् अस्ति न वा सः स्वीकरण स्वभावः अस्ति, परिग्रहः तस्य नास्ति। अतः बलवान् सन्नपि सः अन्यान् न पीडयति, यावत् अपेक्षितं तावदेव संगृह्णाति। अतः तेजस्वी तपसा दीप्तो दुर्धर्षोदरभाजनः सर्वभक्षोपि युक्तात्मा नादत्ते मलग्निवत्। अपरः गुरु अस्ति चन्द्रः। चंद्रमा कदाचित् काल प्रभावेण वर्धते, क्षीयते इत्यादि अस्माभिः दृश्यते, किंतु तद् वस्तुतः चंद्रस्य वा चंद्रमसा वा न भवति, अपितु तस्य कलानां ह्रासो वा वर्धनं वा भवति। चंद्रमा तु तथैव तिष्ठति।
तथैव अस्माकमपि विसर्गाद्य समानान्ताः जननं मरणं षड्भाव विकाराः सर्वेपि देहस्य भवन्ति न तु आत्मनः। आत्मस्तु तथैव तिष्ठति। एवमेव सूर्यः सूर्यस्मात् तेन ज्ञातं कदा अस्माभिः विषयाणाम् उपभोगः कर्तव्यः, कदा विषयस्य त्यागः कर्तव्यः। सूर्यः काले यथा युक्त काले विषयं नाम जलादिकं गृह्णाति, पुनः वृष्टिकाले त्यजति। सविता गोभी रसं भुङ्क्ते इति उच्यते। अतः यथा युक्त काले विषयानां त्यागः कथं कर्तव्यम् इति सूर्यस्मात् अस्माभिः तेन ज्ञातं। गुणैः गुणान् अनुपादत्ते यथा कालं विमुच्यति न तेषु युज्यते योगी गोभिर्गा इव गोपतिः। तथा कपोतः अस्ति। कपोतः कश्चन द्वौ नाम कपोतः कपोतिश्च आस्तां गृहस्थधर्मिणो तौ तयोः अत्यन्त स्नेहः आसीत्। कदाचित् कश्चन नाम ग्राहकः कपोतस्य पुत्रादिकं सर्वं गृहीतवान्। तत्पीडया कपोती अपि तत्रैव पतिता। तद्दृष्ट्वा कपोतः चिन्तयति इदानीं मम पुत्रं नष्टम् अस्ति, पुत्रादिकं सर्वं नष्टम् अस्ति, भार्यापि नष्टा अस्ति, अतः अहम् एकाकी, मम जीवनेन किं भविष्यति, अतः अहमपि स्वयमेव तत्र तस्य यः ग्राहकस्य पार्श्वे गत्वा तत्रैव स्वयं बद्धो भवति। अतः कपोता कश्चनारण्ये कृतनीडो वनस्पतो कपोत्या भार्यया सार्धम् उवास कतिचित् समाः। किंतु अस्माभिरपि तथा एव क्रियमाणम् अस्ति। अत्यंत स्नेहेन अथवा अत्यंत मोहेन वा गृहकुटुम्बादिषु अत्यंत मोहेन अस्माकं स्वयमेव बन्धः स्वस्य बन्धनं क्रियमाणम् अस्ति। अतः तथा अस्माभिः न कर्तव्यम् इति तेन शिक्षितं। यतो हि यः प्राप्य मानुषं लोकं मुक्तिद्वारम् अपावृतं ग्रहेषु खगवत् सक्तः तमारूढच्युतं विदुः। अतः मनुष्य जन्म नाम बहु यत्नेन लभ्यते। तत्र यदि मुक्तिः न लभ्यते चेत् तर्हि सः भवति आरूढच्युतः। अतः किंचित् मार्गे नाम द्वारम् आगत्य यदि न प्रविष्टश्चेत् आरूढच्युतः इति भवति। अतः मनुष्यः आरूढच्युतः न भवेत् इति तेन तथा शिक्षितम्। अजगरः अजगरात् तेन शिक्षितं यद्यत् प्राप्यते, यद्यत् अस्माभिः प्रारब्धवशेन प्राप्यते तद् सन्तुष्टेन उपभोक्तव्यं। तदर्थं बहु यत्नः न कर्तव्यः अथवा बहु तत्र परिश्रमः नापेक्षितः। ग्रासं समृष्टं विरसं महान्तं स्तोकमेव वा यदृच्छयैव आपतितं ग्रसेत् अजगरो क्रिया। अतः यद् प्रारब्धवशात् प्राप्यते तेनैव सन्तोष्टव्यं, बहु तत्र दुःखं न कर्तव्यम् इति शिक्षितम्। तथा समुद्रात् गाम्भीर्यम् इति पूर्वमेव उक्तं। समृद्ध कामो हीनो वा नारायण परो मुनिः नोपसर्पेत न शुष्येत सरिद्भिरिव सागरः। अतः किंचित साफल्यं प्राप्तं चेत् तत्र दर्पः न कर्तव्यः, किंचित काचित् हानिः जाता चेत् तत्र दुःखं न कर्तव्यम् इति सर्वत्र समभावेन वस्तव्यम् इति तेन शिक्षितं। पतंगः आसक्तः न भवेत्, बहुत्र रूपे आसक्ति न भवेत्। यतः कीटः स्वयमेव अग्नौ आसक्तः सन् तत्र पतति, एवं च नष्टो भवति। दृष्ट्वा स्त्रियं देवमायां तद्भावे अजितेन्द्रियः प्रलोभिता पतत्यन्धे तमस्यग्नो पतंगवत्। अतः यः अत्यंत विशेष आसक्तः भवति सः पतंगवत् नष्टो भवति। अतः अस्माभिः विशेषोपि अत्यासक्तः न भाव्यम्। भ्रमरः भ्रमरः यत्र यस्मात् किं कियत् स्वीकर्तव्यम् इति ज्ञातं। भ्रमरः किंचित् किंचित् मधुकरी वृत्त्या किंचित् किंचित् रसं स्वीकरोति, एकस्मादेव पुष्पात् सर्वं न स्वीकरोति। यदि तथा स्वीकरोति चेत् पुष्पमपि नष्टो भविष्यति। अतः स्वयं इति कृत्वा स्तोकं स्तोकं ग्रसेत् ग्रासं देह वर्तेत यावता ग्रहान् अहिंस्य अति नातिष्ठेत् वृत्तिं मधुकरी मुनिः। अतः मधुकरी वृत्ति यथा भवेत् तथा अस्माभिः कर्तव्यमिति। ततः अस्ति गजः। गजः
वन्यगजस्य ग्रहणं कथं भवति? काचित् गजी स्त्रीगजा निर्माय तत्र स्थाप्यते, तेन मोहितः सन् सा तत्र गर्ते पतति, ततः गृहीतो भवति। अतः अस्माभिः तत्र विषयेषु आसक्तैः न भाव्यम्। पदापि युवतीं भिक्षु न स्पृशे दारिवीमपि, स्पृशन् करीव बध्येत करिण्या असंगतः, नादिगच्छे स्त्रियं प्राज्ञः करहिचित् मृत्युमात्मनः, बलादिके सहन्येते गजै अन्यै गजो यथा। ततः अस्ति तस्य मधुहा, अत्यंत संग्रह न कर्तव्य। यथा मक्षिक मधुमक्षिकैः मधुमक्षिकाभिः मधु एकत्रीक्रियते, किंतु तस्य उपभोगः न क्रियते। पश्चात् मधुः आगत्य सर्वं मधु स्वीकृत्य गृहं गच्छति। तेन किं भवति? अतः अत्यंत संग्रहेण तस्य धनस्य वा धनधान्यादीनाम् उपभोगः कर्तुं न शक्यते। तस्मात् यावत् अपेक्षते तावदेव संग्रहः कर्तव्यः। नदेयं नोपभोग्यञ्च लुब्धे यद दुःख संचितं, भुङ्क्ते तदपि तच्चान्यो मधुहेहार्थ विन्मधुः। हरिणः हरिणपि अत्यंत गीतादिषु आसक्तो भवति, तदा सः गृहीतो भवति। अतः श्रोतव्यं श्रुतिवाक्येभ्यः, अत्यंत भगवत कीर्तन व्यतिरिक्त लौकिक गानादीनां बहुश्रवणं न कर्तव्यम् इति अनेन गृहीतं। ग्राम्य गीतं न शृणुयात् यति वनचरः क्वचित्, शिक्षेत् हरिणात् बद्धात् मृगयो गीतिमोहितात्। नृत्यवादित्र गीतानि जुषन् ग्राम्याणि योषिताम्, आसां क्रीडनको वश्य ऋष्यशृंगो मृगीसुतः। अतः ऋषिसिंहः अपि गीतवसादेव मोहितः बभूव इत्यपि निरूपितम्। मीनः मत्स्य, तत्र सोपि जिह्वायां तस्य नियन्त्रणं न भवति इति कारणात् किञ्चित् अस्माभिः तत्र मांसखण्डो वा अथवा अन्नविशेषो वा दीयते चेत् तदानीं तद् भोक्तुं सः आगच्छति, एवं च गृहीतो भवति। अतः जिह्वायाम् अस्माकं रसनेन्द्रिये अस्माकं निग्रहः भवेत्। जिह्वायाति प्रमाथिन्या जनो रसविमोहितः, मृत्युं मृच्छति असद्बुद्धि मीनस्तु बडिशै यथा। पिंगला काचित् वैश्या आसीत्, ततः तेन गृहीतम्। अत्याशा न कर्तव्या, अतः आशारहिततया भाव्यमिति। एवमेव बालात् तेन गृहीतं, बहु सर्वविषयेषु चिन्तनं न कार्यं, सर्वत्र यद् भवितव्यं तद् भवेदेव। अतः न मे मानोस्ता न चिंता ग्रह पुत्रिणाम् आत्मक्रीडा आत्मरतिर्विचरामि बालवत्। द्वावेव चिन्तयो मुक्तो परमानंद आप्लुतो, यो विमुग्धो जडो बाला यो गुणेभ्यः परंगता। द्वावेव पुरुषो सुखी भवतः, एका बालः अपरः योगी यः भवति, सा सर्व विषयान् यः जानाति, तो द्वौ मुक्तो भवतः। अपरः एका अस्ति कुमारी। कुमारीता तेन ज्ञातं, कुमारी एकाकी एव वासः कर्तव्यः। यदि बहुभिः सह वासः क्रियते चेत् तस्य कङ्कणेन यथा शब्दः भवति, नाम विस्तरेण वक्तुं न शक्यते। तस्य हस्ते कङ्कणाः आसन्, किन्तु बहवः यदा आसन् तदा तेषां परस्पर शब्दः जायमानः आसीत्। तेन तया एकैकं कृत्वा सर्वाण्यपि तोटितानि, अपरम् एकैकमेव अवशिष्टं, तदानीं शब्दः न भवति स्म। अतः वासे बहूनां कलहो भवेद्वार्ता द्वयोरपि, एक एव वसेत् तस्मात् कुमार्या इव कङ्कणः। मनः अनन्तरम् एकाग्रता तेन सरकृत् इत्यस्मात् प्राप्तं। यः सरं करोति स्म तेन एकाग्रता कथं कर्तव्या। सर्पः इति विषये तेन ज्ञातं, बहुग्रह निर्माणादिकं न कर्तव्यम्। अध्रुवात्मनः शरीरस्य कृते गृहस्य निर्माणस्य अपेक्षा नास्ति। यथा सर्पः अन्येषां गृहे उषित्वा सुखेन वसति, तथैव अस्माभिरपि वासः कर्तव्यः। ऊर्णनाभिः, स्पाइडर, यथा भगवान् कथं करोति इति चेत् ऊर्णनाभिः स्वयमेव ऊर्णां प्रसार्य
तत्र प्रसारादिकं तत्र संचरति, पश्चात् स्वयं भक्षित्वा अग्रे गच्छति। तद्वत् भगवान् अपि आदौ स्वयं संसारं सृजति, तत्र मनुष्यरूपेण वा जन्तुरूपेण स्वयं विचरति, पश्चात् स्वयं निवृत्तो भवति। अतः यथोर्णा ऊर्णनाभि हृदयात् ऊर्णं सन्तत्य वक्रता तथा विहृत्य भूतानां ग्रसत्येव महेश्वरः। तदनन्तरम् अन्तिमं गुरुः अस्ति पेशकृत इति कीटविशेषः। सः स्वपेक्षया लघुकीटं स्वीकृत्य स्वगृहे संस्थाप्य तं भीषयति। एतावत् भीषयति, तद् भयेन सह तद्रूपतामेव प्राप्नोति। अतः अत्यंत श्रद्धया वा अथवा भीत्या वा यस्य सततं चिन्तनं क्रियते सः तदेव भवति, तद्रूपतामेव याति। अतः यत्र यत्र मनो देहि धारयेत् सकलं धिया स्नेहाद् द्वेषाद् भयाद् वापि याति तत् सारूप्यताम्। कीटः पेशकृतं ध्यायन् कुड्यां तेन प्रवेशिता याति तत् सात्मतां राजन् पूर्व रूपम असंत्यजन। पूर्व स्वरूपम असंत्यजन एव तद्रूपतां प्राप्नोति। तस्मात् अस्माभिरपि ईश्वरस्य सततं चिन्तनं कर्तव्यं, तेन तद्रूपता भविष्यत्येव इत्युक्त्वा अत्रैव विरमामि। श्री गुरुभ्यो नमः।